श्रीमन्नारायणीयम् अष्टमस्कन्धपरिच्छेदम् इरवै अरवदशकं गजेन्द्रमोक्षम् इन्द्रद्युम्नः पाण्ड्यकण्ठाधिराजस्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुंभोद्भूतिसंतक्रोधभारब्दात्व हस्ति भजेती श्वाथैन प्रत्यत् सोपी लेस्तींद्रमस्मृतिधन्यं दुग्धाम्बोधेर्मध्यभाचित्रिकूटे क्रीडन् शैले यूथपोयं वशाभिः सर्वाञ्जन्तून्त्यवर्षिष्टशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैस्तार्तं त्वत्प्रणन्योभिरेमे ुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषिस्वकानां त्वत्सेवाया वैभवा धुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः क्षिप्तैः पूर्वाभ्यस्त्वं निर्विशेषात्मनिष्टं स्तोत्रश्रेष्ठं सोऽन्वगादे परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाध्यैर्नाहमित्य प्रयाते सर्वात्मां त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे त्वत्सारूप्यं प्राप्य दे स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत्सोऽयं भूयसे श्रेयसे स्यात् इत्युक्ते गतस्त्वं धिष्ण्यं विष्णु पाहि वातालयेश गजेन्द्रमोक्षमो अनु इरुवदि आरव दशकं समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द